इदं मैत्री संस्कृता संस्कृति प्रतिष्ठानं सम्प्रति वार्ताः श्रूयन्तां प्रवाचिका पूर्णिमा मुत्नाळ। प्रधानमंत्री नरेंद्र मोदी अवधानं प्रदत्तवान् यत् देशस्य 50% यावत् जनसंख्या निर्णायक प्रक्रियायाः भागः भवेत्। सः अवदत् यत् नारीशक्तिः देशस्य विकासे महत्त्वपूर्णां भूमिकां निर्वहति, तथा च नीतिनिर्धारणे ताभ्यः समुचितं नेतृत्वप्रदानं वर्तमानकालस्य आवश्यकता अस्ति। श्रीमोदी ह्यः लोकसभायां नारीशक्ति वन्दन अधिनियमेत्यस्य संविधान संशोधन सम्बद्धानां त्रयाणां प्रमुखानां विधेयकानां विषये चर्चावधौ इदम् उक्तवान्। चर्चायां भागं स्वीकृत्य समाजवादी दलस्य सांसदः अखिलेश यादवः अवदत् यत् तस्य दलं महिलानाम् आरक्षणस्य समर्थनं करोति, परञ्च सः एतादृशं महत्त्वपूर्णं विधानं शीघ्रतायाम् आनेतुं प्रश्नं पृष्टवान्। सः अवदत् यत् नूतनस्य जनगणना अभियानस्य समाप्तेः अनन्तरम् एव महिला आरक्षण विधेयकं परिवर्तनीयम्। तेलुगुदेशं दलस्य नेत्री डॉक्टर बायरेड्डी शबरी इत्येषा अवदत् यत् अद्यत्वे महिलाः मूलस्तरात् राष्ट्रियस्तरं यावत् राष्ट्रस्य नेतृत्वं कर्तुं सज्जाः सन्ति। शासनक्षेत्रे महिलानां सहभागित्वं वर्धयितुम् उद्दिष्टम् एतत् महत्त्वपूर्णं विधेयकम् आनेतुं सा प्रधानमन्त्रिणं नरेन्द्र मोदिनं प्रति धन्यवादं प्रकटितवती। राज्यसभायां वाजपेयी दलस्य सदस्या मेधा कुलकर्णी इत्येषा अवदत् यत् एतत् नूतनस्य संसदः कृते ऐतिहासिकं क्षणम् अस्ति, यतः महिला आरक्षण विधेयकं भारतस्य विकासे महिलानां शक्तिं सुनिश्चितुं करोति। सा प्रधानमन्त्रिणं नरेन्द्र मोदिनं प्रति धन्यवादं प्रकटयन्ती अवोचत् यत् सम्पूर्णः देशः महिलाः च तं समर्थयन्ति। भाजपेति दलस्य सदस्याः जगदम्बिका पालः अवदत् यत् भारतं लोकतन्त्रस्य जननी अस्ति, तथा च तस्यां लोकतन्त्रस्य जनन्यां ऊनविंशत्यधिक-2000तमे वर्षे लोकसभा निर्वाचने महिलानां प्रतिनिधित्वं 33% यावत् भविष्यति। आकाशवाण्या सह वार्तालापं कुर्वन् श्री पालः आरोपितवान् यत् परिसीमन विधेयकस्य विषये विपक्षिदलानि देशं भ्रमयन्ति। तेन अग्रे उक्तं यत् परिसीमन आयोगस्य निर्माणं भविष्यति, तत् राज्यानाम् अनुसारं भविष्यति। प्रधानमन्त्रिणा नरेन्द्र मोदिना नवदिल्ल्यां ऑस्ट्रिया देशस्य चान्सलर डॉक्टर क्रिस्टियन स्टॉकर इत्यनेन सह वार्तालापः कृतः। उपवेशने भारत ऑस्ट्रिया देशौ खाद्यसुरक्षायां सहकारे सैन्यविषये च आशापत्रं, भयोत्पादन विरोधे संयुक्त कार्यसमूहस्य विषये च अनेकेषां सन्धिपत्राणां च आदानप्रदानं कृतवन्तौ। संयुक्त वार्ताहर सम्मेलनं सम्बोधयन् प्रधानमन्त्रिणा नरेन्द्र मोदिना उक्तं यत् भारतम् ऑस्ट्रिया च मूलसौकर्ये नवीनतायां सुस्थिरतायां च विश्वसनीय सहभागितौ स्तः। श्रीमोदी इत्यपि अवदत् यत् चान्सलर महोदयस्य यात्रया उभयोः देशयोः मध्ये व्यापारः निवेशः च प्रवर्धिताः भविष्यन्ति। गृहसूचीकरणस्य गृहगणनायाः च कृते 27-अधिक-2000 जनगणनायाः प्रथमः चरणः बहुविधराज्येषु केन्द्रशासितप्रदेशेषु च आरब्धः। आन्ध्रप्रदेशस्य कुर्नूल मण्डले ह्यः प्रातः मार्गदुर्घटनायाम् 8 जनाः मृताः, अनेके व्रणिताः। राष्ट्रपतिः द्रौपदी मुर्मुः, उपराष्ट्रपति सीपी राधाकृष्णन् वर्यः, प्रधानमन्त्री नरेन्द्र मोदी वर्यः च मृतकानां प्रति शोकं प्रकटितवन्तः। लोकसभायां भारतस्य परमाणु ऊर्जा कार्यक्रमः स्वदेशी रूपेण परिकल्पितं निर्मितं च तमिलनाडु राज्यस्य कलपक्कम नगरस्य प्रोटोटाइप फास्ट ब्रीडर रिएक्टर इति महत्वपूर्णतां प्राप्नोति इति प्रशंसितम्। लोकसभायाः अध्यक्षः ओम बिर्ला वर्यः अवदत् यत् भारतस्य वैज्ञानिक प्रगति प्रक्रियायां प्रौद्योगिकीय स्वावलम्बन प्रक्रियायां च एषा महती उपलब्धिः अस्ति। लोकसभायाः अध्यक्षः अवदत् यत् एतद् ऐतिहासिकं सोपानं परमाणु ऊर्जा अभियानं गतिं प्रदत्तं, तथा च 70-2000 वर्षपर्यन्तं शुद्ध शून्य ऊर्जा उत्सर्जनं
प्राप्तुं भारतस्य वैश्विक प्रतिबद्धतां सुदृढम् अकरोत् इति वार्ताः। धन्यवादाः।